श्री भागवत भगवान की जय। आइए हम और आप मिलकर के श्रीमद् भागवत जी के महात्म्य के चतुर्थ अध्याय में प्रवेश करते हैं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं नजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतभाषा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कौटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेशस्व भक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः। तदा जय जया रावो रसपुष्टिरलौकिकी चूडप्रसूनवेष्टिश्च मुहुशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढ़ाः सठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत् के विशोध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमारा ऊचुः ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकास्तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिका मत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पंचोग्रपापाश्छलछद्मकारिणः क्रूराः पिशाचा एव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारिकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति सठाहठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वमभूत्पत्तनुमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः स्रोतस्मार्तेषु निष्णातो द्वितीय एव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्दुलिस्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी शुकलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च ग्रहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामस्तयोरासन्न सुखाय गृहादिकम् पश्चाद्धर्माः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवाशांसि दीनेभ्यो यच्छतः सदा
धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा स दुजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने त्रसितो जातस्तडागं समुपेयवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकम् नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरा यतिरुवाच कथं रोदसी विप्रत्वं का ते चिन्तावलीयसी वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम्। ब्राह्मण उवाच किं ब्रवीमीर्षे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कभूषणमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवादुजातयः प्रजा दुःखेन शून्योऽहं प्राणस्त्यक्तुमिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सावन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि बन्धत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमितो जीवितेन मे इत्युक्त्वा सररोदोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य यतिश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमुचेश विस्तरम् यतिर्वाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनाम् शृणु विप्रमयात्येद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्ततेः शगरो दुःखमवापाङ्गः पुरा तथा रे मुञ्चाद्य कुटुम्बाशां सन्न्यासी सर्वथा सुखम्। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नोचित्यजाम्यहं प्राणास्त्वदग्रे शोकमूर्छितः पुत्रादिशोकहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्रागृहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेख विमार्जनात् न यास्यसि सुखं पुत्राद् यथा देवहतोद्यमः तस्यागृहं समालोक्य फलमेकं स दत्तवान् इदं भक्ष्य पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटला तस्य सख्यग्रे चररोदः अहो चिन्तामवोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भः स्यात् गर्भेणोदरवृद्धिता स्वल्पभक्ष्यं ततो शक्तिर्गृहकार्यं कथं भवेत् देवाद्घाटी व्रजेद्ग्रामे पलायेद्गर्भिणी कथं सुखवन्यवशेद्गर्भस्तं कुक्षिः कथमुत्सृजेत् तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं सुदुःखं सुकुमारी कथं शये मन्दायां मयि सर्वस्वं ननन्दा संहरेत्तदा सत्यशौचादिनियमो दुराराध्यः सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः
एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तयेरितम् एकदा भगनी तस्यास्तद्गृहं स्वच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महती हि मे दुर्बला तेन दुःखेन यनुजे कर्माणि किं साव्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं स गर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं तं मत्पतिर्यच्छ सते दास्यति बालकं षाण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलवर्पयभेद्यन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्दुलिं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्नमात्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातिकर्म विधाय च गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं मत्स्वसुश्च प्रसूताया मृतो बालस्तु वर्तते तामाकर्य गृहे रक्ष सातेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनुः सुसुभिर्वकम् सर्वांगसुन्दरं दिव्यं निर्मलं कणकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गौकर्णं तं सुतं दृष्ट्वा गौकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनया बुभौ गौकर्णः पण्डितो ज्ञानी धुन्धकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्जितः दुष्परिग्रहकर्ता च स्वहस्तेन भोजनं सौरः सर्वजनद्वेषी परिवेश्म प्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानं प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः ससङ्गतः तेन वैश्याकुसङ्गेन पित्र्यं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनोररोधः बन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणस्त्यजामि दुःखेन हा कष्ट मम संस्थितं तदानीं तु समागत्य गौकर्णो ज्ञानसंयुतः बोधयामास जनिकं दैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य च धनं तस्य धनं कस्य स्नेहवान् ज्वलते निशम् न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चा ज्ञानं प्रजारूपं मोहतो नरके गतिः न्यपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहं शठः
कर्मणा पतितो नूनं मामुद्धर दयानिधे। गोकर्ण उवाच देहे स्थिमांसे रुधिरे भीमतिं त्यज त्वं जायासुतादिषु सदा ममतां विमुञ्च। पश्यानिशं जगदिदं क्षणभङ्गुनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठः। धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णान्। अन्यैष दोषगुणचिन्तनमासु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वम्। एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः। योक्तो हरेरनुदिनं परिचर्ययाशौ श्रीकृष्णमापुनियतं दशमस्य पाठात्। इति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये व्यपरमोक्षो नाम चतुर्थोत्सवः। श्री बालकृष्ण चरणार्पणमस्तु। श्री बालकृष्ण भगवान की जय। कल हम और आप पंचम अध्याय में प्रवेश करेंगे। जय श्री कृष्ण।